वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः हार्दं स्वागतं सुस्वागतं च व्याहरामः। अहं किशोरचन्द्रपाढी पुरीस्थस्य श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य व्याकरण विभागे आचार्य अस्मि। अधुना लघुशब्देन्दु शेखरस्य कारक प्रकरणम् आश्रित्य व्याख्या करिष्यते। तत्र कारक प्रकरणे आदौ प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति सूत्रं वर्तते। अस्य सूत्रस्य व्याख्यान प्रसंगे नागेशेन लघुशब्देन्दुशेखरे किं प्रतिपादितम् अस्ति एवं च इतः पूर्वं लिखितस्य किम् अभिमतम् इत्यस्मिन् विषये विचारः प्रचलति। तत्र आदौ एतद् ज्ञातव्यम् अस्ति यत् लघुशब्देन्दुशेखरः भवति सिद्धान्तकौमुदी ग्रन्थस्य टीकाग्रन्थः। अतएव आदौ सिद्धान्तकौमुद्यां यत् लिखितम् अस्ति भट्टोजिलिखितस्य जनमतं तत् नागेशेन परिष्कृतं। तदनन्तरं नागेशः स्वकीयं मतं प्रददाति। अत्र पाठ्यांश तत्त्वानि भवन्ति। सूत्रस्य प्रयोजनं, सूत्रस्य अर्थः, प्रथमा विभक्तेः कारकत्वम् अस्ति न वा इति विचारः, एवं च सूत्रार्थ प्रतिपादने लिखितस्य अभिमतम्। एतत् समाश्रित्य व्याख्यानं प्रचलति। आदौ उपद्घातः। तत्र सर्वे जानन्ति एव अपदं न प्रयुञ्जित, न केवला प्रकृतिः प्रयोक्तव्या, नापि केवलः प्रत्ययः प्रयोक्तव्यः इति भाष्यवचनं वर्तते। अनेन भाष्यवचनेन संस्कृतभाषया प्रयोगार्थं पदम् आवश्यकम्। किं तावत् पदम् इति जिज्ञासायां पाणिनिना सूत्रं प्रणीतं सुप्तिगन्तं पदम्। अतएव सुबन्तं तिङन्तं च पदसंज्ञं भवति। एवं च पदसिद्ध्यर्थं विभक्तिः आवश्यकी। पाणिनि व्याकरणे विभक्तिः एका संज्ञा भवति। एतदर्थं विभक्तिश्च इति सूत्रं पाणिनिना प्रणीतं। सुपां तिङां च विभक्ति संज्ञा विधीयते। इतः पूर्वमपि पाणिनेः पूर्वमपि विभक्तिः एका संज्ञा एवं रूपेण प्रयोगः दृश्यते। एवं च विभक्तिः इत्यस्य कः अर्थः इत्यस्मिन् विषयेपि उक्तिः अस्ति। संख्या कारकबोधयित्री विभक्तिः अथवा पतंजलिना उक्तं संख्या कर्मादयश्च विभक्त्यर्थः इति। तत्र विभक्ति विषये अपि विचारः वर्तते। विभक्तिः द्विधा भवति सुप्तिं भेदेन। तत्र सुप् विभक्ति भवति, तिङ् विभक्तिः अपि भवति। तत्र को नाम सुप् इति जिज्ञासायाम् अस्माभिः ज्ञायते सुप् इति एकः प्रत्याहारः। सुप् प्रत्याहारे 21 प्रत्ययाः सन्ति। तत्रापि एकवचन द्विवचन बहुवचन भेदेन प्रत्ययाः त्रिधा भवन्ति। प्रत्येक वचने
सप्तसंख्यकाः प्रत्ययाः सन्ति। एवं च प्रथमा विभक्ति द्वितीया विभक्ति इत्यादि भेदेन अपि सप्तधा भवन्ति। एवं प्रकारेण एकविंशति प्रत्ययाः भवन्ति। प्रथमा विभक्तौ सु औजस्, द्वितीया विभक्तौ अम् औट् सस्, तृतीया विभक्तौ टाभ्यां भिस्, चतुर्थी विभक्तौ ङेभ्यां भ्यस्, पंचमी विभक्तौ गशीभ्यां भ्यस्, षष्ठी विभक्तौ गस् उष् आम्, सप्तमी विभक्तौ ङे ओम सुप्। एवं क्रमेण तत्र विभाजनं भवति। एते एकविंशति प्रत्ययाः सन्ति, एतेषां विभागः एवं भवति। तत्र प्रथमा विभक्तौ त्रयः प्रत्ययाः सन्ति अथवा तिस्रः विभक्तयः, यथा शु औ जस्। अत्र एतेषां त्रयाणां प्रत्ययानां विधानार्थं पाणिनिना एकं सूत्रं प्रणीतं। शु औ जस् अम् औट् सस् टाभ्यां भिष् एवं इत्यादिना सूत्रेण एतेषां त्रयाणां प्रत्ययानां विधानं भवति। एवं च कस्मात् एते प्रत्ययाः विधीयन्ते इति प्रश्ने ज्ञप् प्रातिपदिकात् इति सूत्रमस्ति। अतएव ज्ञवन्तात् अवन्तात् प्रातिपदिकात् च एते प्रत्ययाः विधीयन्ते। तर्हि एतत् प्रातिपदिकार्थ लिंग परिमाण वचनमात्रे प्रथमा इति सूत्रं पाणिनिना किमर्थं प्रणीतम् इति प्रश्नः समायाति। तत्र सु औ जस् अम् औट् सस् इति सूत्रं यद्यपि पाणिनिना प्रणीतम्, एवं च अनेन एकत्व द्वित्वादि संख्यायाः बोधः भवति, तथापि विशेष अर्थ व्यवस्था अनेन सूत्रेण नैव विधीयते। यदि एतेषां प्रत्ययानां एकत्व द्वित्व बहुत्वादीनाम् अर्थाः सन्ति, तर्हि सर्वत्र पर्यायतापत्तिः स्यात्। कुत्र सुविभक्तिः, कुत्र अम् विभक्तिः, कुत्र टा विभक्तिः इति निर्देशः नास्ति। यदि एकवचने सुविभक्तेः प्रयोगः भवति एवं अम् विभक्तेः प्रयोगः भवति, टा विभक्तेः प्रयोगः भवति, तर्हि पर्यायतापत्तिः स्यात्। एतदर्थं तत्र विशेष अर्थ व्यवस्था दर्शयितुं पाणिनिना प्रातिपदिकार्थ लिंग परिमाण वचनमात्रे प्रथमा इति सूत्रं प्रणीतम्। अनेन सूत्रेण प्रथमा विभक्तिः विधीयते। कस्मिन् अर्थे सु औ जस् प्रत्ययानां विधानं भवति इति जिज्ञासायां पाणिनिना उक्तं प्रातिपदिकार्थमात्रे प्रथमा, लिंगाधिक्ये प्रथमा, परिमाणमात्रे प्रथमा, लिंगमात्रा वचनमात्रे च प्रथमा इति। लिंगमात्राधिक्ये परिमाणमात्रे वचनमात्रे च प्रथमा स्यात्। अस्य सूत्रस्य कः अर्थः इति प्रश्ने उक्तम् अस्ति यत् पदं पदं प्रतिपदं प्रतिपदम् अर्हति इति प्रातिपदिकं, प्रातिपदिकस्य अर्थः प्रातिपदिकार्थ इति। अत्र प्रातिपदिकार्थश्च लिंगं च परिमाणं च वचनं च इति विग्रहे इतरतर योग द्वंद्व समासे प्रातिपदिकार्थ लिंग परिमाण वचनानि इति समस्त पदं निष्पन्नम्। तत्र चतुर्थसु अर्थेषु चकारः वर्तते, यथा समुच्चयः, अन्वाचयः, इतरेतरः, समाहारः। तत्र अन्वाचये समुच्चये समासः नैव भवति। इतरतर अर्थे समाहारे अर्थे च द्वन्द्व समासः चार्थे द्वन्द्वः इति सूत्रेण विधीयते। अत्र तु
इतरेतरयोगद्वन्द्वः भवति। अतएव बहुवचननिर्देशः प्रातिपदिकार्थ लिङ्गपरिमाणवचन वचनानि इति रूपं निष्पन्नम्। तदनन्तरं मात्रशब्देन साकम् अस्य समासः भवति। प्रातिपदिकार्थ लिङ्गपरिमाणवचनानि एव इति विग्रहे एवार्थकमात्रशब्देन साकं मयूरव्यञ्जकादित्वात् समासः भवति। अतएव प्रातिपदिकार्थ लिंग परिमाण वचन मात्रम इति पदं निष्पद्यते। तत्र सप्तमी विभक्तौ एकवचने प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे इति सप्तम्यन्तं पदं निष्पन्नं भवति। अस्य अर्थः भवति प्रातिपदिकार्थमात्रे लिंगमात्रे परिमाणमात्रे संख्यामात्रे च प्रथमा विभक्तिः इति अस्य सूत्रस्य अर्थः भवति। तत्रापि प्रश्नः आगच्छति, द्वन्द्वादौ द्वन्द्वमध्ये द्वन्द्वान्ते च श्रूयमाणं पदं प्रत्येकम् अभिसंबध्यते। अनेन नियमेन द्वन्द्वान्ते यः मात्रशब्दः वर्तते तस्य मात्रशब्दस्य प्रत्येकम् अन्वयः भवति। अतएव मात्रशब्दस्य अन्वयः प्रातिपदिकार्थपदेन लिङ्गपदेन वचनपदेन संख्यापदेन च भवति। अतएव अर्थः भवति प्रातिपदिकार्थमात्रे लिङ्गमात्रे परिमाणमात्रे वचनमात्रे च प्रथमा इति। तत्र अपरः प्रश्नः आगच्छति, प्रथमा विभक्तेः कारकत्वम् अस्ति न वा? अत्र कथम् एतादृशः प्रश्नः आगच्छति इति जिज्ञासायां तत्र कारके इति अधिकारसूत्रम् अस्ति। अस्मिन् अधिकारे प्रातिपदिकार्थसूत्रं नायाति। एवञ्च कारके इत्यस्य व्युत्पत्तिः भवति करोति इति कारकम्। किं करोति इति प्रश्ने कर्तृकर्म व्यपदेशान् करोति इति कारकम्, अथवा क्रियाजनकं कारकम्, अथवा क्रियान्वयित्वं कारकम्, अथवा क्रियाहेतुः कारकम्, क्रियानिमित्तं कारकम् इत्यादीनि बहूनि लक्षणानि व्याकरणशास्त्रे दृष्टानि भवन्ति। तत्र सर्वत्र क्रिया आवश्यकी। यथा क्रियायोगे कर्मादीनां विभक्ति भवति तथैव अत्र स्थितिः नास्ति। यतो हि क्रियायाः अभावे अपि कृष्णः श्रीः ज्ञानं घटः पटः इत्यत्र प्रथमा विभक्ति भवति। अत्र क्रियायोगः नास्ति। यदि क्रियायोगः नास्ति तर्हि कथं कारकत्वम् इति प्रश्नः समुदेति। अस्य प्रश्नस्य समाधानार्थं नागेशेन त्रीणि कारणानि प्रदर्शितानि। एवञ्च तैः सिद्धान्तितं यत् प्रथमा विभक्तेः अपि कारकविभक्तित्वम् अस्ति। तत्र प्रथमं कारणं भवति क्रियायोगे एव प्रथमा विभक्ति भवति। तत्र कथं क्रियायोगः? घटः पटः श्रीः ज्ञानम् इत्यत्र क्रियायाः अन्वयो नैव भवति, क्रिया अपि न श्रूयते। तर्हि कथं क्रियायोगः? नागेशेन उच्यते अन्ततः सर्वत्र अस्ति क्रियायाः सत्वात्। अर्थात् सर्वत्र साक्षात् क्रियायोगः नैव भवति। कुत्र साक्षात् क्रियायोगः? अन्यत्र परंपरया च क्रियायोगः भवति। यथा कर्तृकारकस्य साक्षात् क्रियायोगः भवति, किन्तु अधिकरणकारकस्य साक्षात् क्रियायोगः नास्ति।
परंपरया तत्र क्रियायोगः भवति। तथैव अत्रापि प्रथमा विभक्तेः परंपरया क्रियायोगः भवति। यथा रामः पठति, चैत्रः गच्छति इत्यादौ क्रिया श्रूयते। यत्र क्रिया न श्रूयते, घटः पटः इत्यादौ, तत्रापि क्रिया अस्ति एव। तत्र अस्ति क्रिया विद्यते, घटः अस्ति, पटः अस्ति, एवं रूपेण तत्र बोधः भवति। यतैव क्रियायोगः वर्तते। तेन प्रथमा विभक्तेः प्रातिपदिकत्वम् अस्ति इति सूच्यते। तत्र द्वितीयं कारणं भवति आख्यातार्थकर्त्रादिना अभेदान्वयेन तद्वारकः क्रियायोगः बोध्यः। आख्यातं नाम तिङ्, आख्यातस्य अर्थः नाम तिङ् प्रत्ययस्य अर्थः। तिङ् प्रत्ययस्य चत्वारः अर्थाः सन्ति: कर्ता, कर्म, संख्या, कालः। तत्र कर्तृवाच्ये कर्ता, कर्मवाच्ये कर्म इति। एवं च उभयत्र संख्या वर्तते, कालः अपि वर्तते। अतएव आख्यातार्थः यः कर्ता, तस्य कर्तुः क्रियया साकम् अन्वयः भवति। अथवा प्रथमान्तपदस्य कर्तुः इत्यनेन साकम् अन्वयः भवति। एवं च कर्तुः क्रियया साकं वृत्तित्वसम्बन्धेन अन्वयः भवति। अतएव परंपरया प्रथमान्तस्य क्रियया साकम् अन्वयः लभ्यते। अतएव प्रथमा विभक्तेः कारक विभक्तित्वम् अस्ति। तृतीयं कारणं नागेशेन प्रदर्शितं, यत् प्रथमा विभक्तेः कारक विभक्तित्वेन भाष्ये व्यवहारात् इति। अर्थात् सहयुक्ते अप्रधाने इति सूत्रं भाष्ये वर्तते। तत्र व्याख्यान प्रसंगे पतंजलिना उक्तं यत् अस्मिन् सूत्रे अप्रधान ग्रहणं मास्तु। यदि अप्रधान ग्रहणं न स्यात् तर्हि कुत्र तृतीया विभक्ति इति प्रश्नः। तत्र प्रधाने तृतीया स्यात्, अप्रधाने अपि तृतीया स्यात्, उभयत्र तृतीया भविष्यति। कथम अप्रधान ग्रहणं न करणीयम् इति पतंजलिना उक्तम् इति प्रश्ने भाष्यकारेण समाहितम् उपपद विभक्तेः कारक विभक्तिः बलीयसी इति। अर्थात् प्रथमा विभक्तेः कारक विभक्तित्वम् अस्ति। अतएव अस्याः विभक्तेः बलवत्वात् तृतीया विभक्तिः नैव भविष्यति। यथा पुत्रेण सह आगतः पिता इत्यत्र प्रथमा विभक्तिः प्राप्नोति, तृतीया विभक्तिः अपि प्राप्नोति। किन्तु अत्र प्रथमा विभक्तेः बलवत्वात् कारक विभक्तित्वात् प्रथमा एव स्यात्। अनेन भाष्य व्याख्यानेन ज्ञायते यत् प्रथमा विभक्तिः अपि कारक विभक्तित्वम् अस्ति। अनेन प्रकारेण नागेशेन प्रथमा विभक्तेः कारक विभक्तित्वं साधितम्। अधुना दीक्षितमते प्रातिपदिकार्थ विचारः इति विषयः आलोच्यते। अस्मिन् सूत्रे प्रातिपदिकार्थः इति पदम् अस्ति। अस्य पदस्य को अर्थः इति प्रश्नः आगच्छति। प्रातिपदिकार्थ शब्देन कस्य ग्रहणं भवति इत्यपि प्रश्नः आगच्छति। अस्मिन् प्रसंगे नागेशेन दीक्षितेन च विचारः कृतः। आदौ नागेशमतं प्रस्तूयते। नागेशः कथयति पंचकं प्रातिपदिकार्थ अर्थात जातिः, व्यक्तिः, लिंगम, संख्या, कारकम इति पंचकं प्रातिपदिकार्थ भवति।
पंचकं प्रातिपदिकार्थः इति पक्षं समाश्रित्य न्यूतोपस्थितिकः प्रातिपदिकार्थः इति लिखितेन सिद्धान्तितम्। यतोहि यदि प्रातिपदिकार्थ इति कथनेन लिंगस्यापि ग्रहणं भवति तर्हि अत्र सूत्रे लिंगग्रहणं व्यर्थं भवति। लिंगग्रहणं व्यर्थीभूय ज्ञापयति नियमयति यत् नियतोपस्थितिकः प्रातिपदिकार्थः इति। अतएव दीक्षितमते अत्र सूत्रे लिंगग्रहणं व्यर्थं, यतोहि पंचकं प्रातिपदिकार्थ इति पक्षे लिंगस्यापि बोधः भवति, लिंगस्यापि ज्ञानं भवति। अतएव यदि न्यूतोपस्थितिकः प्रातिपदिकार्थः भवति तर्हि अस्य कः अर्थः? न नियता, व्यापिका, निश्चिता, व्यापकीभूता उपस्थितिः नाम ज्ञानं जस्य स नियतोपस्थितिकः। अर्थात यत्र यत्र शब्दः तत्र तत्र सो अर्थः, अथवा यत्र व्यापकी यो अर्थः व्यापकः जाति लिंग संख्या कारक रूपः नियतः सः प्रातिपदिकार्थः। यथा कृष्ण इति उक्ते कृष्ण व्यक्तिः, कृष्णत्व गुणः, धर्मः, क्रिया, लीला पुरुषोत्तमत्वम् एकवचनं कारकं च प्रतीयते। अथवा यस्मिन् प्रातिपदिके उच्चारिते यस्य अर्थस्य नियमेन भानं भवति स प्रातिपदिकार्थः। उदाहरणं यथा राम इति प्रातिपदिके उच्चारिते यस्य अर्थस्य राम व्यक्तेः मर्यादा पुरुषोत्तमस्य तस्य क्रियायाः एकवचनं कारकं च प्रतीयते सः प्रातिपदिकार्थः। अत्र प्रश्नः समुदेति, यदि नियतोपस्थितिकः प्रातिपदिकार्थ इति प्रातिपदिकार्थस्य स्वरूपम् अंगीक्रियेत तर्हि सिंहो माणवकः इत्यत्र प्रातिपदिकार्थत्वं नास्ति, नियतोपस्थितिकत्वम् अपि नास्ति। नियतोपस्थितिकत्व अभावे प्रातिपदिकार्थस्य अभावः, प्रातिपदिकार्थस्य अभावे प्रथमा विभक्तिः नैव सिद्ध्यति इति प्रश्नः समागच्छति। कथम् इति चेत् सिंह इति उक्ते सिंहत्वं, सिंहः, समवायः, एकवचनम् इत्यादीनां बोधः भवति। यदा सिंहमाणवकः इति उच्यते तदा सिंहत्वं, सिंहः, समवायः, सिंहसदृशः, एकवचनम् इत्यादीनां बोधः भवति। अत्र सदृशार्थः अधिकं भासते, अतएव नियतोपस्थितिकत्वं नास्ति। नियतोपस्थितिकत्वाभावे प्रातिपदिकार्थत्वम् अपि न सिद्ध्यति। अतएव प्रातिपदिकार्थमात्रे प्रथमा इति कथं प्रथमा भविष्यति इति प्रश्नः। अस्य प्रश्नस्य समाधानार्थं नागेशेन उच्यते यत् अत्र नियतोपस्थितिकत्वम् अस्ति एव। कथम् इति चेत् यदा सिंहशब्दस्य शक्यार्थः वर्तते तं शक्यार्थम् आदाय प्रातिपदिकार्थमात्रे प्रथमा भवति। एवं च माणवकशब्दस्य यः शक्यार्थः तं शक्यार्थं समाश्रित्य प्रथमा विभक्तिः विधीयते। यदा सिंहो माणवकः त्यो अनयोः पदयोः अन्वयः भवति तत्र अन्वय अनुपपत्तिः भवति। तत्रैव अस्माभिः सिंहसदृशे लक्षणा क्रियते। एवं च
अन्वय अनुपपत्ति पूर्विका लक्षणा पदे एव इति नागेशेन उक्तम। अतएव शक्यार्थम आदाय यदा सुविभक्तेः विधानं भवति तत्र नियतोपस्थितिकत्वम् अस्त्येव। अतएव उच्यते शक्यतावच्छेदक आरोप एव लक्षणा। अतएव सिंहमाणवकः इत्यत्र न कोऽपि दोषः इति नागेशस्य अभिमतं भवति। तदनन्तरम् अपरः प्रश्नः भवति, अत्र सूत्रे लिंगग्रहणस्य किं प्रयोजनम्? लिंगग्रहणस्य प्रयोजनविषये नागेशः कथयति यत् अत्र सूत्रे लिंगग्रहणं न कर्तव्यं, पंचकं प्रातिपदिकार्थः इति पक्षे लिंगस्यापि प्रातिपदिकार्थपदेन ग्रहणं भवति। अतएव लिंगग्रहणं व्यर्थं। यत्र लिंगस्य आधिक्यं भवति तत्रैव लिंगाधिक्ये प्रथमा विधीयते। यथा तटः तटि तटम् इति। तटः तटि तटम् इत्यत्र तटशब्दस्य नियमितरूपेण एकस्य लिंगस्य बोधः न भवति। कदा स्त्रीत्वस्य बोधः, कदा पुंस्त्वस्य बोधः, कदा नपुंसकत्वस्य बोधः भवति। यदा पुंस्त्वस्य बोधः भवति तदा तटः इति प्रयोगः, यदा स्त्रीत्वस्य उपस्थितिः भवति तदा तटी इति प्रयोगः, यदा नपुंसकस्य उपस्थितिः भवति तदा तटम् इति प्रयोगः भवति। अत्र नियतरूपेण कस्यापि लिंगस्य उपस्थितिः नैव भवति। अतएव तटः तटि तटम् इत्यत्र प्रथमा विधानाय लिंगग्रहणम् आवश्यकम् इति लिखितेन प्रतिपादितम्। तर्हि प्रातिपदिकार्थमात्रे प्रथमा इत्यस्य किम् उदाहरणं भवितुम् अर्हति इति जिज्ञासायां दीक्षितः कथयति, अलिंगाः नियतलिंगाश्च प्रातिपदिकार्थ इत्यस्य उदाहरणम्। अलिंगाः नाम अव्ययपदं, यथा ऊचैः नीचैः। नियतलिंगः नाम यत्र नियतरूपेण एकस्य लिंगस्य उपस्थितिः भवति, यथा कृष्णः, श्रीः, ज्ञानं। कृष्णः इत्यत्र पुल्लिंगस्य बोधः, श्रीः इत्यत्र स्त्रीलिंगस्य बोधः, एवं ज्ञानम् इत्यत्र नपुंसकलिंगस्य बोधः भवति। अतएव अलिंगा नियतलिंगाश्च प्रातिपदिकार्थ इत्यस्य उदाहरणम्। एवं यत्र अनियतलिंगत्वं तत्र लिंगाधिक्ये प्रथमा इति प्रथमा भवति। तदनन्तरं दीक्षितमते अत्र सूत्रे परिमाणग्रहणस्य किं प्रयोजनम् इत्यस्मिन् विषये विचारः करिष्यते। अत्र सूत्रे यथा प्रातिपदिकार्थमात्रे प्रथमा भवति, लिंगाधिक्ये प्रथमा भवति, तथैव परिमाणमात्रे प्रथमा भवति। अत्र प्रश्नः समागच्छति यत् अत्र सूत्रे परिमाणग्रहणम् अपि न करणीयम्। परिमाणमात्रे प्रथमा इत्यस्य उदाहरणं भवति द्रोणो व्रीहि इति। तत्र द्रोणो इत्यत्र प्रातिपदिकार्थमात्रे प्रथमा इति प्रथमा वस्तु, परिमाणग्रहणं मास्तु। यदि द्रोण शब्दस्य नियतलिंगत्वं नास्ति तर्हि लिंगाधिक्ये प्रथमा इति प्रथमा भवतु। यतोहि कोशे स्त्रियाम् आढकद्रोणौ इति वचनम् अस्ति। अनेन अस्य नियतलिंगत्वं नास्ति। अतएव लिंगाधिक्ये इति प्रथमा भवतु। परिमाणग्रहणं किमर्थम् इति प्रश्नः आयाति। तदुपरि दीक्षितेन उक्तं द्रोणो व्रीहि इत्यत्र परिच्छेद्य परिच्छेदक भावेन अन्वयार्थं सूत्रे परिमाणग्रहणं कृतम्। किमर्थं न यदि द्रोण शब्दात् प्रातिपदिकार्थमात्रेषु विभक्ति भवति, व्रीहि शब्दात् अपि प्रातिपदिकार्थमात्रेषु विभक्ति भवति,
तर्हि अनयोः अभेदान्वयः स्यात्। किन्तु माप्यमापक भावः परिच्छेद्य परिच्छेदक भावः एवं प्रकारेण बोधः नैव भविष्यति। अतएव सूत्रे परिमाण ग्रहणं क्रियते। परिमाणं नाम परिमीयते, तोलनं क्रियते, माप्यमापक भावः बोध्यते, येन साधनेन तत् परिमाणं भवति। परिमाणं दृणोब्रीहि इत्यत्र उभयत्र यदि एकस्मिन् अर्थे अर्थात प्रातिपदिकार्थे प्रथमा विधीयते तर्हि अनयोः अभेदान्वयः स्यात्। माप्यमापक भावः अथवा परिच्छेद्य परिच्छेदक भावः न गम्यते। यतोहि परिच्छेद्यं नाम परिच्छेतुं तोलितुं पृथक् कर्तुं योग्यः परिच्छेद्यः एवं परिच्छिन्नति अन्येभ्यः व्रीहिभ्यः पृथक् करोति इति परिच्छेदकः। द्रोणः भवति परिच्छेदकः, व्रीहि भवति परिच्छेद्यः। अनयोः परिच्छेद्य परिच्छेदक भाव संबंधः यथा अवगम्येत तदर्थं सूत्रे परिमाण ग्रहणम् इति दीक्षितस्य मतं भवति। द्रोण घटकस्य सुप्रत्ययस्य व्रीहौ परिच्छेद्य परिच्छेदक भावेन संबंधेन यथा अन्वयः स्यात् तदर्थं सूत्रे परिमाण ग्रहणं कृतम् इति दीक्षितेन समाहितम्। अर्थात द्रोण शब्दात् सुविभक्ति भवति। द्रोण शब्दस्य अर्थः भवति परिमाणं, सुविभक्तेः अपि अर्थः भवति परिमाणं। द्रोणः भवति विशेष परिमाणं, सु भवति सामान्य परिमाणम्। अनयोः सामान्य विशेष रूपेण अभेदान्वयः भवति। अत्रापि प्रश्नः आगच्छति, यदि एकस्मिन् अर्थे प्रयोगः भवति, यदि द्रोण शब्दस्य अर्थः भवति परिमाणं, सुविभक्तेः अर्थः भवति परिमाणं, तर्हि कथम् अभेदान्वयः भवति? वस्तुतः विशेष सामान्य भेदेन अभेदान्वयः भवति एव। तदनन्तरं सुविभक्तेः व्रीहौ इत्यत्र अन्वयः भवति। परिच्छेद्य परिच्छेदक भाव संबंधेन अन्वयः भवति। अतएव सिद्धान्तकौमुद्याम् उक्तं प्रकृत्यर्थे परिमाणे प्रत्ययार्थस्तु अभेदेन संसर्गेण विशेषणम्। प्रकृत्यर्थे परिमाणे अर्थात प्रकृति भवति द्रोणः, तस्य अर्थः भवति परिमाणं। प्रत्ययार्थे नाम प्रत्ययः भवति सु, तत्रापि अर्थः भवति परिमाणम्। अनयोः अभेद संबंधेन अन्वयः भवति। तदनन्तरं प्रत्ययार्थस्तु परिच्छेद्य परिच्छेदक भाव संबंधेन व्रीहौ विशेषणम् इति विवेकः इति सिद्धान्तकौमुद्यां मूले लिखितम् अस्ति। अतीव सुविभक्तेः अन्वयः व्रीहौ इत्यनेन साकं भवति, तत्र संबंधः भवति परिच्छेद्य परिच्छेदक भाव संबंधः। एतदर्थम् अभेदान्वय बोधार्थम् अत्र परिमाण ग्रहणं न कर्तव्यं, केवलं भेदान्वय बोधार्थं माप्यमापक भाव बोधनार्थं परिच्छेद्य परिच्छेदक भाव बोधनार्थं सूत्रे परिमाण ग्रहणम् आवश्यकम् इति दीक्षितस्य मतम्। तदनन्तरं प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति सूत्रे वचन मात्रे प्रथमा इति प्रथमा विधीयते। यदि पंचकं प्रातिपदिकार्थ पक्षः अस्माभिः स्वीकरिष्यते तर्हि पंचकम् इति पदेन संख्याः अपि ग्रहणं भवति। पंचकं पदेन
जातिः व्यक्तिः लिंगम संख्या कारकम एतेषां ग्रहणं भवति। अतएव संख्यायाः अपि ग्रहणं भवति। वचनं नाम संख्या। यदि वचन शब्दस्य अर्थः भवति संख्या, संख्यायाः अंतर्भावः प्रातिपदिकार्थे भवति, तर्हि प्रातिपदिकार्थमात्रे प्रथमा इति प्रथमा भवतु। किमर्थं सूत्रे वचनग्रहणम् इति जिज्ञासायां दीक्षितेन उक्तम् एकः द्वौ बहवः इत्यत्र प्रथमा विधानाय सूत्रे वचनग्रहणं कृतम्। किमर्थम् एक शब्दात् सुविभक्तिः न भवति, द्विशब्दात् अविभक्तिः न भवति, बहुशब्दात् जस् विभक्तिः प्रातिपदिकार्थमात्रे प्रथमा इति सूत्रेण किमर्थं नैव भवति? यतो हि एक इति प्रातिपदिकार्थः, द्वि इति प्रातिपदिकार्थः, बहु इति प्रातिपदिकार्थः। तर्हि प्रातिपदिकार्थमात्रे प्रथमा कथं नैव भविष्यति इति प्रश्नः। तदुपरि दीक्षितेन समाहितं यत् उक्तार्थानाम् अप्रयोगः इति न्यायः वर्तते। अनेन न्यायेन एकशब्दात् सुविभक्तिः, द्विशब्दात् अविभक्तिः, बहुशब्दात् जस् विभक्तिः नैव प्राप्नोति। सुविभक्तेः एकत्वरूपः अर्थः भवति, एक प्रातिपदिकस्यापि एकत्वरूपः अर्थः भवति। अतएव उक्तस्य कथितस्य यह अर्थः यत् तस्मिन् अर्थे पुनरपि प्रयोगः न भवति। यदि एतादृशः प्रयोगः भवति तर्हि पुनरुक्तिदोषः समापतति। एतत्तु न समीचीनम्। एतदर्थं सूत्रे वचनग्रहणम् आवश्यकम् इति दीक्षितेन उक्तम्। सुविभक्तेः यः एकत्वरूपः अर्थः सः अर्थः एक इति प्रातिपदिकेन उक्तः। औ इत्यस्य द्वित्वरूपः अर्थः भवति, सः अर्थः द्विशब्देन उक्तः भवति। यस् इत्यत्र बहुत्वरूप अर्थः भवति, सः अर्थः बहुशब्देन उक्तः भवति। अतएव उक्तार्थानाम् अप्रयोगः इति न्यायेन अत्र सुविभक्तेः प्राप्तिः अथवा औविभक्तेः प्राप्तिः अथवा जस् विभक्तेः प्राप्तिः नैव भवति। सूत्रे वचनग्रहणसत्वात् वचनमात्रे प्रथमा इति नियमेन एकशब्दात् सुविभक्तिः, द्विशब्दात् अविभक्तिः, बहुशब्दात् जस् विभक्तिः विधीयते। एतदेव वचनग्रहणस्य प्रयोजनम्। अत्रापि प्रश्नः समुदेति, यदि एकशब्दात् एकत्वरूपः अर्थः अस्माभिः अवबुध्यते, गम्यते, तर्हि सुविभक्तेः आवश्यकता नास्ति। तर्हि किमर्थम् अत्र विभक्तेः प्रयोगः भवति? यदि प्रातिपदिकात् एव अर्थबोधः भविष्यति तर्हि विभक्तेः आवश्यकता नास्ति। अत्र नियमः अस्ति, अपदं न प्रयुञ्जीत, न केवला प्रकृतिः प्रयोक्तव्या, न केवलः प्रत्ययः प्रयोक्तव्यः। अतएव पदम् आवश्यकम्। पदसाधुत्वार्थम् एव अत्र विभक्तेः विधानम् आवश्यकम्। एतदर्थं सूत्रे वचनग्रहणं पाणिनिना कृतम्। अत्र प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा। अस्य सूत्रस्य विषये दीक्षितस्य किम् अभिमतं तदेव आधृत्य विचारः अस्माभिः कृतः। नागेशस्य किम् अभिमतं एतत्तु द्वितीयपाठ्यांशे चर्चा करिष्यते। अधुना अस्य विषयस्य सारांशः मया उपस्थाप्यते। आदौ अस्य सूत्रस्य किं प्रयोजनम् इति प्रश्ने केवलं विशेष अर्थव्यवस्थां दर्शयितुं कारकप्रकरणं प्रारभते अथवा प्रातिपदिकार्थसूत्रं प्रारभते।
कर्म अर्थे का विभक्ति एवं कर्तरी का विभक्ति, संप्रदाने का विभक्ति, अपादाने का विभक्ति, अधिकरणे का विभक्ति इति विशेष अर्थ व्यवस्था दर्शयितुम एव कारक प्रकरणं प्रारब्धम। तत्र कस्मिन् अर्थे प्रथमा विधीयते इति विशेष अर्थ व्यवस्था निरूपयितुम एतत् सूत्रं पाणिनिना प्रणीतम्। तत्र यदा अस्माभिः विचार्यते प्रातिपदिकार्थमात्रे प्रथमा भवति तर्हि प्रातिपदिकार्थ विषये अपि विचारः विहितः। पंचकं प्रातिपदिकार्थः इति पक्षः दीक्षितेन स्वीकृतः। पंचकं प्रातिपदिकार्थः इति पक्षं समाश्रित्य न्योतोपस्थितिकः प्रातिपदिकार्थः इति प्रातिपदिकार्थस्य स्वरूपं दीक्षितेन प्रतिपादितम्। एवंच प्रातिपदिकार्थमात्रे प्रथमा इत्यस्य उदाहरणम् उचैः नीचैः कृष्णः श्रीः ज्ञानम् इति प्रदर्शितम्। लिंगग्रहणस्य उदाहरणम् अपि दत्तं। तटः तटि तटम्। यदा नियतलिंगाः अनियतलिंगाः तत्र प्रातिपदिकार्थमात्रे प्रथमा भवति, यत्र अनियतलिंगः तत्र लिंगाधिक्ये प्रथमा भवति। अनयोः यानेव भेदः। तदनन्तरं परिमाणमात्रे प्रथमा विभक्ति भवति। अस्य उदाहरणं भवति द्रोणः व्रीहिः। द्रोणः व्रीहि इत्यत्र परिच्छेद्य परिच्छेदक भाव संबंधेन अन्वय बोधः भवति इति दीक्षितस्य अभिमतं भवति। द्रोण शब्देन साकं सुविभक्तेः अभेदान्वयः सुविभक्तेः व्रीहौ इत्यत्र भेदान्वयः भवति इति तस्य आशयः। किन्तु अभेदः संसर्गः न भवति। संसर्गः नाम संबंधः, अभेदः न संबंधः इति वैयाकरणानां मतम् अस्ति। नागेशेनापि लघुशब्देन्दुशेखरे उक्तम् अभेदस्तु न संसर्गः। एवं च परमलघुमञ्जूषायां लघुमञ्जूषायां विस्तृतरूपेण नागेशेन एतद् उक्तं यत् अभेदः न संबंधः। यदि अभेदः संबंधः भवितुं नार्हति तर्हि प्रकृत्यर्थे परिमाणे प्रत्ययार्थस्तु अभेदेन संसर्गेण विशेषणम् इति दीक्षितेन कथम् उक्तम्। अभेदः न संसर्गः अत्रापि प्रमाणम् अस्ति। यदि अभेदः संसर्गः भवति, अभेदः संबंधः भवति तर्हि राहुश्चिरः इत्यत्र कथं बोधः भवति इति प्रश्ने व्यपदेशिवत् भावः अंगीकृतः पतंजलिना। तत्र भेदे एव संबंधः भवति, भेदे एव षष्ठी विभक्ति भवति। तर्हि राहो जः राहु तत् स एव शिरः अत्र कथम् अभेद प्रतीतिः इति प्रश्नः पतंजलिना उपस्थापितः। यदि अभेदः संबंधः स्यात् अयं प्रश्नः न उत्थापितः स्यात् तेन। अतएव अभेदः न संसर्गः भवति। किन्तु अत्र अभेदेन संसर्गेण इत्यत्र अयमेव अर्थः भवति। अत्र न कोऽपि अन्यः भिन्नः संबंधः गृह्यते, केवलं विशेष्य विशेषण भाव संबंधः एव गृह्यते। अतएव द्रोणव्रीहि इत्यत्र विशेष्य विशेषण भाव संबंध बोधनम् एव भवति इति तस्य आशयः भवति। परिमाण मात्रे प्रथमा इत्यस्य उदाहरणं द्रोणव्रीहि, वचन मात्रे प्रथमा इत्यस्य उदाहरणं भवति एकः द्वौ बहवः। एवं च प्रथमा विभक्तिः अपि कारक विभक्तित्वम् अस्ति इति
बहुभिः प्रमाणैः तैः संसाधितम्। एवं सिंहमाणवकः इत्यत्रापि प्रथमा भवितुम् अर्हति, अत्र न कोऽपि दोषः इत्यपि नागेशेन प्रतिपादितम्।